कृष्णयजुर्वेदीय तैत्तिरीय उपनिषत् प्रथमशिक्षावल्ली मेधादिसिद्धार्थ आवहनिन्दि होममन्त्राः व्याहृत्युपासनमन्त्राः अनुवागं 7 मुതൽ 12 वरे। यच्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृताः समीन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमां कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वानां कुर्वाणाचीरमात्मनः वासाहुंसि मम गावच्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजनेसानि स्वाहा श्रेयान्वस्य सोसानि स्वाहा तं द्वाभगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं त्वयि भृजे स्वाहा यथा प्रवधायन्ति यथा मासा अहर्जरम् एवं मा ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभागि प्रमापद्य स्वाम् भूर्भुवः सुवरिदिवा एदा तिस्रो व्याहृतयः तासामुहस्मेतां चतुर्थीं माहाचमस्वप्रवेदयते मह इति तद्ब्रह्मां स आत्माम् अङ्गान्यन्या देवताः भूरिदिवा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिदिवा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिदिवा ऋजः भुव इति सामानि सुवरिदि यजुगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे देवा महीयन्ते भूरिदि वै प्राणः भुव इत्यपानः सुवरिदि व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एतच्छतस्रचतुर्था चतस्रचतस्रो व्याहृतयः तायो वेद स वेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति
शान्ति शान्ति।